किं भो अहं बालिका अस्मि केवलं केशकर्तनं कृतवती। अस्तु अस्तु भवती कुत्र गच्छति? अहं तु गृहं गमिष्यामि। किमर्थं गच्छति? अरे भवती न जानाति खलु किं वदतु? अरे नवरात्र अवकाशं भवति तर्हि अहं गृहं गमिष्यामि इदानीं। एवं वा? भवत्याः गृहं कुत्र अस्ति? मम गृहं तु ओडिसायाम् अस्ति। मम गृहमपि ओडिसा अस्ति। एवं वा? आम्, तर्हि चलति मिलित्वा? चलतु चलतु आगच्छतु। मिलित्वा गच्छामः। चलो।